द्वितीयम् एककं नैतिकता। आमुखं लोके सर्वे मानवाः सुखम् इच्छन्ति। सर्वे स्वसुखार्थं प्रयत्नं कुर्वन्ति। तेन कदाचित् अन्येषां हानिरपि सम्भवेत्। एवं यदा लोके अव्यवस्था तदा व्यवस्थायै कश्चन नियमः अपेक्षितः। भारतस्य राज्याङ्गं सर्वेषां राष्ट्राणां राज्याङ्गानि अतिश्येते। स्वातन्त्र्यं, धर्मेतरत्वं, समत्वं, बहुस्वरता, नीतिः इत्यादीनि मूल्यानि अस्माकं राज्याङ्गस्य माहात्म्यं वर्धयन्ति। एतानि कथं जीवने प्रयोक्तव्यानि इति नीतिबोधो महत्तमः सूक्तिरत्नानि सह स्वप्नोऽपि पुष्पितः इति पाठत्रयेण बोधयति। चतुर्थः पाठः नीतिबोधो महत्तमः। एतत् चित्रं किं सूचयति? एतत् युष्माभिः पूर्वं दृष्टं किम्? आमुखं कथाः न केवलं बालानाम् अपि तु सर्वेषामपि प्रियाः एव। सर्वासु अपि भाषासु कथाप्रपञ्चः अतिविस्तृतः। संस्कृतवाङ्मयं कथासाहित्येन सम्पुष्टं भवति। कथानां प्रयोजनेषु अन्यतमो भवति नीतिबोधः। तमधिकृत्य एकां चित्रकथां पठामः। कोसलाधिपः क्षेमदर्शी स्वराज्यं पालयति। सः तस्य सचिवान् अत्यधिकं विश्वसिति। किन्तु सचिवाः राज्यकोषात् धनम् अपहरन्ति। राज्यस्य दुरवस्थां राज्ञे निवेदयितुम् आगतान् जनान् भटाः सचिवाज्ञया निवारयन्ति। राजा कार्यमिदं न जानाति। तदा कश्चन मुनिस्तत्र आगत्य रहसि राजानं कथयति। भोः राजन्, सचिवाः अस्माकं राज्यधनम् अपहरन्ति। सचिवानां कापट्यं कथं बहिरानयामि? उपायमेकं वदामि। एकैकम् अमात्यम् आहूय अपरः अपराधी इति वदतु। ते स्वयमेव अपराधिनं सूचयिष्यन्ति। राजा एकैकं सचिवमाहूय इतरे अपराधिना इति वदति। राज्ञः प्रीतिं सम्पादयितुम् एकैकोऽपि सचिवः अपरेषां दोषान् सविस्तरं राज्ञे निवेदयति। राजा सचिवान् दण्डयति। मुनिः प्रच्छन्नवेषं परित्यज्य राजानं नमति। आश्चर्येण तदानीं राजा मुनिवेषधारी स्वस्य भट एव भवति इति ज्ञात्वा तस्य नीतिबोधं प्रशंसति। विगणय्यात्मवृत्तिश्च राष्ट्ररक्षणकर्मसु व्यापृता मानवाः सर्वे नीतियुक्ता मनीषिणः।